अध श्रीसूक्तं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां ममावह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं वित्तेयं गामस्वं पुरुषाणाम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारमार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपव्यये श्रियं रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवादुष्टमुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां ऋणे।